नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। इदानीं वयं मेघदूतस्य अन्तिमभागस्य अथवा दशमश्लोकस्य विषये वयम् आलोचनां करिष्यामः। तां चावश्यं दिवसगणना तत्परामेकपत्नी मव्यापन्नामविहतगतिर्द्रक्ष्यसि भ्रातृजायाम्। आशाबन्धाः कुसुमसदृशं प्रायसो ह्यङ्गनानां सद्यः पाति प्रणयहृदयं विप्रयोगे रुणद्धि। नंबर 1 तां चावश्यम् इत्यत्र कस्याः दर्शनं प्रस्तौत कविः भ्रातृजायायाः यज्ञपत्न्याः। नंबर 2 तां चावश्यम् इति श्लोकस्य प्रयोगं कविः किमर्थम् अकरोत्? पत्नीनाशः व्रतस्खलन आशंका निवारणाय। नंबर 3 दिवसगणना तत्परामेकपत्नीम् इत्यत्र तत्परां शब्दस्यार्थः कः? आसक्ताम्। नंबर 4 दिवसगणनाम् इत्यस्यार्थः कः? अवशिष्ट दिन संख्यानाम्। नंबर 5 अव्यापन्नाम् इत्यस्यार्थः कः? जीवन्तीम् अथवा अमृताम्। नंबर 6 एक पत्नी का पतिव्रता अथवा सपत्न रहिता। नंबर 7 भ्रातृजाया शब्दस्यार्थः कः? प्रजावती मद्भ्रातृ सदृशा अथवा भ्रातृपत्नी सदृशा। नंबर 8 अविहतगतिः इत्यस्यार्थः कः? अविच्छिन्नगमनम्। नंबर 9 आशा शब्दस्यार्थः कः? अस्मिन् श्लोके भवति। तृष्णाबन्धनं कामना। अतः उच्यते अमरकोशे आशा तृष्णा दिशोर्मता। नंबर 10 प्रणय हृदयम् इत्यस्यार्थः कः? प्रेमयुक्त चित्तम्। नंबर 11 कुसुम सदृशम् इत्युक्ते किम्? पुष्पतुल्यम् सुमनस्तुल्यम्। नंबर 12 कुसुमं किम्? पुष्पम्। नंबर 13 विप्रयोगाः नाम किम्? विच्छेदाः अथवा वियोगाः। नंबर 14 सद्यः कीदृशं पदं भवति? अव्ययपदम्। नंबर 15 सद्य शब्दस्यार्थः कः? तत्क्षणम् अथवा हठात् अथवा सहसा अथवा अतर्कित भावेन। नंबर 16 अंगना का स्त्री
अथवा अबला। नंबर 17 अंगना काः भवन्ति। पतिः प्रत्यागमनाय या एव प्राणान् धारयन्ति ताः अंगनाः भवन्ति। नंबर 18 आशाबन्धः कीदृशः भवति। कुसुमसदृशः। नंबर 19 यक्षपत्नी पत्युरागमनस्य दिनानि कै गणयामास पुष्पैः। नंबर 20 आशापूर्ण पुष्पं कीदृशं भवति। मधुरम। नंबर 21 अबलानां मनः कः विप्रयोगे अवरुणद्धि आशाबन्धः। नंबर 22 अबला का स्त्री। नंबर 23 गणना अत्र कति प्रत्ययाः सन्ति। त्रयः। नंबर 24 गणना इत्यत्र ये त्रयः प्रत्ययाः सन्ति ते के। णिच् युज् टाप्। णिच् युज् टाप्। णिच् प्रत्यय युज् प्रत्यय टाप् प्रत्यय एते त्रय प्रत्ययाः सन्ति। नंबर 25 दिवस गणना विग्रह वाक्यं कथं भवति। दिवसानां गणना। नंबर 26 दिवस गणना अत्र समासः कः भवति। षष्ठी तत्पुरुष समासः भवति। नंबर 27 तत्परा शब्दस्यार्थः कः। आसक्ता। नंबर 28 अव्यापन्ना अत्र कः समासः। नय्य तत्पुरुष समासः। नंबर 29 एक पत्नी विग्रह वाक्यं कथं भवति। एकः पतिः यस्याः सा। नंबर 30 एक पत्नी अत्र समासः कः। बहुव्रीहि समासः। नंबर 31 एक पत्नी अत्र प्रत्ययः कः। ङिस् प्रत्ययः। नंबर 32 एक पत्नी अत्र केन सूत्रेण ङिस् प्रत्ययो भवति। नित्यं सपत्न्यादिषु ङिस् इत्यनेन सूत्रेण। नंबर 33 एक पत्नी इत्यस्याः भिन्नं विग्रह वाक्यं किं भवति। एका चासौ पत्नी चेति। नंबर 34 एक पत्नी अत्र समासः कः भवति। कर्मधारय समासः। एक पत्नी इत्यत्र कौ द्वौ समासौ भवतः बहुव्रीहि कर्मधारय समासौ भवतः। नंबर 36 यज्ञ संयोगे पुरुषस्य का सहाया भवति। पत्नी। अतः उच्यते पतिर्ना यज्ञ संयोगे इत्यनेन सूत्रेण। नंबर 37 भ्रातृजायां विग्रह वाक्यं कथं भवति।
भ्रातुः जाया ताम। नंबर 38 कासाम दर्शने पापम भवति परस्त्री दर्शने। नंबर 39 मेघस्य कृते परस्त्री दर्शनम किमर्थम पापाय नैव भवति भ्रातृजाया कारणात्। नंबर 40 अविहता विग्रहवाक्यम कथम भवति न विहता। नंबर 41 अविहता अत्र समासः कः नञ् तत्पुरुष समासः। नंबर 42 अवश्यम कस्य विशेषणं भवति दर्शन क्रियायाः। नंबर 43 बन्धः अत्र प्रत्ययः कः घञ् प्रत्ययः। नंबर 44 आशाबन्धः विग्रहवाक्यं कथं भवति आशा एव बन्धः। नंबर 45 आशाबन्धः अत्र समासः कः रूपक कर्मधारय समासः। नंबर 46 कुसुम सदृशं विग्रहवाक्यं कथं भवति कुसुमेन सदृशं। नंबर 47 कुसुम सदृशं समासः कः तृतीया तत्पुरुष समासः। नंबर 48 पुरंध्रीणां चेतः कुसुम सुकुमारं भवति इति कः कथयति भवभूतिः। नंबर 49 स्त्रीणां चेतः कीदृशं भवति पुष्पतुल्यं सुकुमारम्। नंबर 50 अंगनानां विग्रहवाक्यं कथं भवति प्रशस्तानि अंगानि यासां ताः। अंगना इत्यत्र न प्रत्यय केन सूत्रेण भवति अंगना इत्यत्र न प्रत्यय केन सूत्रेण भवति लोमादि पामादि पिच्छादिभ्य सनै लचः अनेन सूत्रेण न प्रत्यय भवति। 54 अंगना नाम अंग शब्दात् केन गणसूत्रेण अंगना इति पदं सिद्ध्यति अंगात् कल्याणे अनेन गणसूत्रेण। नंबर 55 अंगना का भवति विशेषांगस्त्वंगना सुंदरांगयुक्ता स्त्री विशेषांगस्त्वंगना सुंदरांगयुक्ता स्त्री। नंबर 56 प्रायशः अत्र प्रत्ययः कः शस् प्रत्ययः। नंबर 57 प्रायशः इत्यत्र केन सूत्रेण शस् प्रत्ययो भवति बहुहल्पार्था छंद कारकादन्यतरस्याम् अनेन सूत्रेण। नंबर 58 कुसुम सदृशम् अत्र अलंकारः कः लुप्तोपमालंकारः।
नंबर 59 तांचावस्यम इति पद्ये अलंकारकः अर्थान्तरन्यासालंकारः। नंबर 60 अवश्यम कीदृशम अव्ययपदम भवति निश्चयार्थकम अव्ययपदम भवति। अवश्यम विग्रहवाक्यम कथम भवति न वश्यम। 62 अवश्यम इत्यत्र समासः कः नञ् तत्पुरुष समासः। अवश्यम इत्यत्र प्रत्ययः कः यत् प्रत्ययः। अवश्यम इत्यत्र यत् प्रत्ययः केन सूत्रेण जायते अजो यत् इत्यनेन सूत्रेण। 65 च कीदृशम अव्ययपदम भवति पादपूर्णार्थकम। नंबर 66 कालिदासेन संदेशाः केन प्रेषिताः मेघेन। नंबर 67 पूर्वमेघे सर्पमाहत्य कति श्लोकाः सन्ति 63। नंबर 70 उत्तरमेघे सर्पमाहत्य कति श्लोकाः सन्ति 52। 71 मेघदूतस्य स्रोतग्रन्थः कः भवति रामायणम् अतः उच्यते यथा कालिदासः कथयति। पवनतनयं मैथिली बोलमुखी सा इति पद्यं कथयति। 72 संस्कृत शास्त्रेषु के कान दूतरूपेण प्रेषयामासुः। नंबर 1 रामायणे श्रीरामः हनुमन्तं। नंबर 2 महाभारते युधिष्ठिरः श्रीकृष्णं। नंबर 3 मेघदूते कालिदासः मेघम्। नंबर 4 किरातार्जुनीये युधिष्ठिरः वनेचरम्। नंबर 5 शिशुपालवधे इंद्रः नारदम्। नंबर 6 नैषधीय चरिते श्रीहर्षः हंसम्। नंबर 7 हंसा संदेशे वेदांत देशिकाः हंसम्। नंबर 8 मलयदूते धोई कवि मलयम्। नंबर 9 बायसदूते भागीरथीनंद शर्मा बायसम्। एवं रूपेण अन्येपि दूतरूपेण कवयः प्रेषितवन्तः। एतावत् पर्यन्तं वयं मेघदूतस्य विषये आलोचनां कृतवन्तः। श्वः अन्यस्य कस्यापि एकस्य विषयस्य उपरि वयम् आलोचनां करिष्यामः। अस्मात् सर्वेभ्यः धन्यवादाः। नमो नमः।